सार परमामाद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम् ॐ शान्तिः शान्तिः शान्तिः। भ्राजभास धुर्विद्युतोर्जी प्रीजुग्रावस्तुवः क्विप् इत्यनेन सूत्रेण अष्टभ्यः धातुभ्यः तच्छिलादिकर्तृर्थे क्विप् प्रत्ययः विहितः। तन्मध्ये द्वयोः धात्वोः विचारं वयं ह्यः एव कृतवन्तः। भ्राज धातोः क्विप् प्रत्यये कृते सति तस्य सर्वापहारी लोपः भवति। क्विप् प्रत्ययस्य भ्राज इति प्रातिपदिकं सम्पद्यते। तस्मात् स्वादि प्रत्यये कृते सुप्रत्यये कृते सति सुप्रत्ययस्य हल्ज्ञाभ्यो दीर्घास्तुतिस्य पृक्तं हल् इति सूत्रेण लोपे सति भ्रश्च भ्रश्च सृज मृज यज राज भ्राज चुषांशः इत्यनेन सूत्रेण षत्वे कृते झलां जुषोन्ति इत्यनेन सूत्रेण लकारादेशे सति भ्राड तदनन्तरं वावसाने इति सूत्रेण वैकल्पिकचर्त्वे कृते सति भ्राट् भ्राड् भ्राजौ भ्राजा भ्राजं भ्राजौ भ्राजः। तथा च भास इति धातोः भास्रिदीप्तौ इत्यस्मात् धातोः अपि क्विप् प्रत्यये कृते सति क्विप् प्रत्ययस्य लोपे सति भास इति प्रातिपदिकं प्रथमाया एकवचने भाः प्रत्ययस्य तु लोपः भवति। धातोः अवयवभूतस्य सकारस्य ऋत्वं विसर्गः भाः भासौ भासः। अग्रे तृतीयः धातुर्वर्तते धुर्वी। तृतीयः धातुर्वर्तते धुर्वी हिंसायाम् अयं धातुः। अस्मात् धातोः क्विप् प्रत्यये कृते सति धुर्व क्विप् क्विप् प्रत्ययस्य सर्वपारी लोप तु भवत्येव। धुर्व रेफात् अग्रे वकारः वर्तते धुर्व इत्यत्र अस्मिन् धातौ रेफात् परस्य वकारस्य लोपविधानाय सूत्रं वर्तते। रेफात् परस्य वकारस्य छकारस्य वा लोपविधानाय सूत्रम् अग्रिमं प्रवर्तते राल्लोपः। रात् पंचमी विभक्ते एकवचनं लोपः प्रथमा विभक्तेः एकवचनं। रेफात् छोः लोपः स्यात्। रेफात् परस्य छकारस्य वकारस्य च लोपः स्यात्। कदा? झलादौ किंगिति। क्विप् प्रत्यय परे रहते अथवा झलादौ कितिंगिति प्रत्यय परे सति रेफात् परस्य छकारस्य वकारस्य वा लोपः स्यात् इति विधीयते सूत्रेण। प्रकृतस्थले धुर्व इति धातुः धुर्व अस्मात् धातोः क्विप् प्रत्यये कृते सति क्विप् प्रत्यये परे वर्तते। रेफात् परः वर्तते वकारः धुर्व धुर्व रेफात् अनन्तरः कः वर्णः वकारः तस्य अनेन सूत्रेण लोपः विधीयते क्विपि प्रत्यये परे सति। क्वौ क्वौ इत्युक्ते क्विप् क्विप् प्रत्यये परे सति क्विप् क्विन् उभयोः ग्रहणाय क्वौ इति अत्र लिखितम्। वकारस्य लोपः भवति प्रकृतेन सूत्रेण। लोपे सति किम् अवशिष्यते धातोः धुर्। किम् अवशिष्टं धुर्। क्विप् प्रत्ययस्य तु लोपः धुर् इति प्रातिपदिकं संजायते। कृत्तद्धित् समासाष्टसूत्रेण धुर् इत्यस्य प्रातिपदिक संज्ञा भवति। प्रथमा विभक्तेः एकवचने सु प्रत्ययः आगच्छति एकवचनस्य धुर् सु सु प्रत्ययस्य यः सकारः तस्य हलिङ्ग्याभ्यो दीर्घासुतिस्य पृक्तं हल् सूत्रेण लोपः भवति। धुर् इति अवशिष्टं
तदनन्तरं रेफान्तः अयं धातुर्वर्तते, प्रातिपदिकमपि वर्तते, धातुः अपि वर्तते। यतः फिफ् विट् विजन्ता धातुत्वं न जहति, फिप् प्रत्ययान्ताः शब्दाः धातुत्वस्य परित्यागं न कुर्वन्ति। अतः प्रातिपदिके सत्यपि अयं धातुर्वर्तते एव। रेफान्त अयं धातुः। रेफान्तस्य बकारान्तस्य वा उपधायाः इकः दीर्घः स्यात् जलिपदान्ते च। कस्य सूत्रस्य वृत्तिः? रेफस्य वान्तस्य वा उपधाया इकः दीर्घः पदान्ते जलि रोरुपधाया दीर्घ इकः इति सूत्रेण किं भवति? रेफान्तस्य बकारान्तस्य च उपधायाः इकः दीर्घः भवति। धुर् अत्र रेफान्त अयं धातुः, अस्य धातोः उपधाभूतः यः उकारः वर्तते तस्य अनेन सूत्रेण दीर्घः विधीयते। दीर्घे सति धूर् किम् अभवत्? धूर्। रेफस्य स्थाने खरवसानयोर्विसर्जनीयः इति सूत्रेण विसर्गे सति धूः इति रूपं सम्पद्यते। धूः। प्रातिपदिकं किं वर्तते? धुर् इति प्रातिपदिकम्। अग्रे तु धुरौ धुरः, धुरं धुरौ धुरः, धुरः। धुरान् कथं तत्र? तस्मात् छसो नः पुंसि। तस्मात् इत्युक्ते पूर्वसवर्ण दीर्घः यत्र भवति तत्र नकारः भवति, शसः सकारस्य स्थाने। तस्मात् छसः नः पुंसि पूर्वसवर्ण दीर्घातः, तत्र सकारस्य स्थाने भवति नकारः। पूर्वसवर्ण दीर्घ यदा भवति उभयोः स्थाने, तदा अवशिष्टस्य सकारस्य स्थाने नकारादेशः भवति पुल्लिङ्गे। धुरः तृतीया विभक्तौ धुरा। धूर्भ्यां यत्र पदसंज्ञा भवति तत्र पूर्वोरुपधाया दीर्घैकः इति सूत्रेण दीर्घः भवति। धूर्भ्यां धूर्भिः, धुरे धूर्भ्यां धूर्भ्यः, धुरः धूर्भ्यां धूर्भ्यः, धुरः धुरोः धुरां, धुरी धुरोः धूर्षु धूर्षु इति। तत्र रेफस्य विसर्गः अपि भवेत् एकस्मिन् पक्षे, खरवसानयोर् विसर्जनीयः, खर् परे वर्तते, तत्र किं भवति? रेफस्य स्थाने विसर्गः भवति। विसर्गे सति धूस्सु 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 इति अपि तत्र भवति। धूषु तत्र किं? विसर्गे सति विसर्जनीयस्य सः इति सूत्रेण सकारः अपि भविष्यति। सकारे सति धूस्सु। तत्र अहम् एतत् चिन्तयन् अस्मि, उकारः पृष्ठे वर्तते, अग्रे विसर्जनीयस्य सः इति सूत्रेण यः सकारः तस्य स्थाने षत्वं भवेत्। तत्र षत्वे सति अग्रे अपि षत्वं, धूषु इति रूपं। वाशरी इति सूत्रेण एकस्मिन् पक्षे विसर्गः, अपरस्मिन् पक्षे धूषु इति रूपं। धूषु। हे धूः, हे धुरौ, हे धुरः। तृतीयः धातुः समाप्तः। चतुर्थः धातुर्वर्तते द्युत्। द्युत् इति धातोः पिप् प्रत्यये कृते सति द्युत् पिप्, पिप् प्रत्ययस्य सर्वपारि लोपः भवति, किन्तु पिप् प्रत्ययः अस्तु तस्य लोपः अत्र अन्यत्र कार्यं कर्तव्यमस्ति। धातुर्वर्तते द्युत्, वि उपसर्गः अस्ति, विद्युत्। प्रातिपदिकं किं वर्तते? विद्युत्। विद्युत् विद्युतो विद्युतः, अनेन प्रकारेण रूपाणि भवन्ति। अग्रे धातुर्वर्तते ऊर्जी। ऊर्जी टिक्निर्देशः वर्तते, धातुः अस्ति ऊर्ज। ऊर्ज बलप्राणनयोः, ऊर्जा वयं वदामः न वा, ऊर्जा नास्ति मयि, इत्युक्ते यत् सामर्थ्यं शरीरे भवति तस्मिन् अर्थे वर्तते अयं धातु ऊर्ज। अस्मात् धातोः पिप् प्रत्यये कृते सति तस्य च लोपे सति ऊर्ज इति प्रातिपदिकं सम्पद्यते।
ऊर्ज इति प्रातिपदिकस्य किं भवति? चोः कुः इति सूत्रेण तत्र कुत्वं भवति। यतः भ्रश्च भ्रज्य सृज मृज यज राज भ्राज छषां तत्र नास्ति अयं धातुः, अतः अत्र षत्वं न भवति, अपि तु सुप्रत्ययस्य लोपे सति ऊर्ज इत्यस्यैव पदसंज्ञा पदान्ते वर्तते जकारः, तस्य पदान्तस्य जकारस्य स्थाने चोः कुः इति सूत्रेण कुत्वं भवति। कुत्वम् इत्युक्ते ककारः, तस्य च स्थाने वावसाने इति सूत्रेण वैकल्पिकचर्त्वे कृते सति ऊर्ख ऊर्ग ऊर्जौ ऊर्जः ऊर्जम् ऊर्जौ ऊर्जः ऊर्जा ऊर्ध्भ्याम् ऊर्ग्भिः ऊर्जे ऊर्ग्भ्याम् ऊर्ग्भ्यः ऊर्जः ऊर्ग्भ्याम् ऊर्ग्भ्यः ऊर्जः ऊर्जोः ऊर्जाम् ऊर्जी ऊर्जोः ऊर्क्षु ऊर्क्षु। जकारस्य स्थाने कुत्वेन गकारः, खरीच सूत्रेण ककारः, तदनन्तरम् आदेशप्रत्यययोः इति सूत्रेण, पूर्वं तु आदेशप्रत्यययोः सूत्रेण षत्वं भवति, तदनन्तरं खरीच सूत्रेण गकारस्य स्थाने ककारादेशः भवति। ऊर्क्षु ज्ञातम् एतद् रूपम्, ऊर्क्षु इति रूपं कथं साधय रूपं एतत्। तर्हि कुत्र ध्यानं वर्तते तव? ऊर्ज अग्रे सु वर्तते, ऊर्ज सु, ऊर्ज इत्यस्य पदसंज्ञा भवति स्वादिष्व सर्वनामस्थाने इति सूत्रेण। पदत्वा तत्र किं भवति? चोः कुः इति सूत्रेण ऊर्ज इत्यस्य जकारस्य स्थाने गकारादेशः भवति, कवर्गादेशेन गकारादेशः भवति। गकारादेशे सति का स्थितिः? ऊर्ग अग्रे सु ऊर्ग, ऊर्ग गकारः क वर्गे आगच्छति, अतः किं भवति? आदेशप्रत्यययोः इति सूत्रेण सुप्रत्ययस्य सकारस्य स्थाने मूर्धन्यषकारादेशः भवति। मूर्धन्यषकारादेशे सति ऊर्ग षु ऊर्ग षु, तदनन्तरं गकारस्य स्थाने खरीच सूत्रेण ककारः भवति। ककारे सति ऊर्ख षु ऊर्ख षु, ककार शकारयोः मिलित्वा भवति क्ष ऊर्क्षु। हे ऊर्ख हे ऊर्जौ हे ऊर्जौ हे ऊर्जः। तदनन्तरं धातुर्वर्तते प्री, अस्मात् धातोः क्विप् प्रत्यये सति प्रत्यय कित् वर्तते, गुणस्तु न भवति, किन्तु अत्र रिद्धनोः न रीतैत् धातोः, रीतैत् धातोः इति सूत्रेण धातोः दीर्घरीकारस्य स्थाने इकारादेशः भवति। इकारादेशः स्यात्, किन्तु रीतैत् धातोः अस्य सूत्रस्य अपवादभूतं सूत्रमेकं वर्तते, उदोष्ठ्यपूर्वस्य। यदि ऋकारान्तात् धातोः ओष्ठ्यवर्णः पूर्वः स्यात्, ओष्ठ्यवर्णः यदि पूर्वः स्यात् चेत् तत्र दीर्घरीकारस्य स्थाने इकारादेशः न भवति, अपि तु उकारादेशः भवति। पुरन् रपर सूत्रेण रपरकः भवति पुर् इति प्रातिपदिकं। किं प्रातिपदिकं वर्तते? पुर् इति प्रातिपदिकं। क्विप् प्रत्ययस्य तु सर्वथा लोपः एव। सुप्रत्ययः आगच्छति पुर्, सुप्रत्ययस्य सकारस्यापि हलिङ्ग्याभ्यो दीर्घासुतस्य पृक्तं हल् सूत्रेण लोपः भवति, पुर् इति वर्तते। अत्र दीर्घविधानाय किं सूत्रं वर्तते? धूः इत्यत्र येन सूत्रेण दीर्घः, तथैव अत्रापि तेनैव सूत्रेण दीर्घः भवति। धूः इत्यत्र उपधायाः इकः दीर्घः केन सूत्रेण विहितः? इक उपधाया दीर्घः। मूर्खानन्द, केन सूत्रेण दीर्घः भवति? धूः धुरौ धुरः, तत्र धू तत्र दीर्घः केन सूत्रेण कृतः? न चिन्तनं न अस्मिन् समये अपि पठनं सम्यक्। रोरुपधाया दीर्घैकः, रोरुपधाया दीर्घैकः इति सूत्रेण
रेफान्तस्य धातोः उपधायाः इकः दीर्घः भवति पदान्ते। दीर्घे सति पूर् वर्तते, पूर् रेफस्य विसर्गे सति पूः, पूः पुरौ पुरः, पुरं पुरौ पुरः, पुरा पूर्भ्यां पूर्भिः, यत्र पदसंज्ञा तत्र दीर्घः भवति उपधायाः। पुरे पूर्भ्यां पूर्भ्यः, पुरः पूर्भ्यां पूर्भ्यः, पुरः पुरोः पुरां, पुरी पुरोः पूर्षु, पूर्षु पुहुषु इति। इदानीम् अस्मिन् विषये श्रवणाय तो पूर्षु इति सम्यक् प्रतिभाति, किन्तु कथम् अत्र विसर्गः न भवति इत्यस्मिन् विषये अहम् अनन्तरं वक्ष्यामि। पूर्वमपि धूर्षु वा धूषु तत्रापि श्रवणे शत् दोषः प्रतिभाति। तत्र ससजुषो रुः इति सूत्रेण रुत्वं तु न जातमस्ति, अपि तु तत्र किं भवति, तथैव खरवसानयोर्विसर्जनीयः इति सूत्रेण तत्र साक्षात् विसर्ग एव भवेत्। भवतु नाम विसर्गे सत्यपि किं भवेत्, विसर्जनीयस्य सः इति सूत्रेण पक्षे तु सकारादेशः भविष्यति, किन्तु तत्र षत्वकरणाय यत् सूत्रं तस्यापि प्रवृत्तिस्तु भवेत्येव। धूषु तत्र षत्वकरणाय प्रवृत्तिर्कथं न भवेत् इति शङ्का वर्तते, किन्तु एकं निषेधकं सूत्रमत्र वर्तते, स्मर्यते वा? चतुर्षु तत्र रेफस्य स्थाने विसर्गः न कृतः। शरी वा शरी न शरी इति किमपि वर्तते, शरी परे सति किं भवति, रेफस्य स्थाने विसर्गादेशो न भवति। आमोदयाद्देशात् विलम्बः जातः, कश्चन आगतवान् आसीत्, अतः पाठः प्रचलन् अस्ति। यदि समयः वर्तते चेत् शृणोतु भवान्। शरोचि इति सूत्रं वर्तते, अचि परे सति शरः, अरे तत् तेन सूत्रेण तु द्वित्वं निषिध्यते, किन्तु रोः सुपि इति सूत्रं, रोः सुपि। सुप् प्रत्यये परे सति रु इत्यस्य रेफस्य एव विसर्गः भवति, नान्यस्य। अतः धुर् इत्यस्मिन् प्रातिपदिके, पुर् इत्यस्मिन् प्रातिपदिके वा यः रेफः वर्तते स रेफः रु इत्यस्य रेफः अस्ति वा? ससजुषो रुः इति सूत्रेण विहितः यः रु वर्तते तस्य रेफः अस्ति। धुर् सु इत्यत्र वा पुर् सु इत्यत्र सः रेफः भिन्नः वर्तते, रेफ से भिन्न न सः रेफः ससजुषो रुः इति सूत्रेण जातः अस्ति वा? नास्ति। सुप् प्रत्यये परे सति रु इत्यस्य रेफस्य एव विसर्गः भवति, अन्यस्य रेफस्य विसर्गः न भवति। भास इत्यपि धातु न, तत्र तु किं वर्तते, ससजुषो रुः, तत्र रुत्वं तु भवत्येव। भास् अग्रे सु वर्तते, तत्र पदान्ते वर्तते सकारः। न, तत्र प्रथमा एकवचने, तस्य प्रथमा विभक्ते एकवचनौ वचने न तत्र रुत्वस्य प्रसङ्गः, तत्रापि रुत्वं जातमस्ति एव। भास् सु प्रथमायाः एकवचने, तस्मिन् विषये भवान् पृच्छन् अस्ति वा? तत्र किं वर्तते, भास् सु, सु इत्यस्य सकारः अवशिष्टः, तस्य हलङ्ग्याभ्यो दीर्घः सुतिस्य पृक्तं हल्, सूत्रेण लोपः। इदानीं धातोः यः सकारः तस्य स्थाने रुत्वं जातमेव। कथं? ससजुषो रुः, रु तु अस्ति एव। सुप् इत्युक्ते किं, प्रथमायाः विभक्तेः एकवचनस्य प्रत्ययः वर्तते, सु वर्तते, सुप् नास्ति, प्रत्यय सु अस्ति, सुप् नास्ति। सुप् प्रत्ययः कस्यां विभक्तौ वर्तते? सप्तमी विभक्ते बहुवचने सुप् प्रत्ययः वर्तते, तत्र रोः सुपि सूत्रं कार्यं करोति। रो रेव विसर्गः सुपि, तत्र सप्तमी विभक्ते बहुवचने भास् सु, तत्रापि किं भवति, भास सकारस्य रुत्वं भवत्येव। केन सूत्रेण? भास् सु इत्यत्र भास् इत्यस्य सकारस्य रुत्वं केन सूत्रेण?
ससजुषो रु इति आदेशः केन सूत्रेण भवति इति प्रश्नः मम वर्तते। ससजुषो रुः इति सूत्रेण तत्र तु रुत्वं भवत्येव। भास् सु तत्र भारु इति भवत्येव सुपरे सति भवति न वा भवति किम्? अहं यद् वदन् अस्मि तत्र ध्यानमस्ति अस्ति काठिन्यं किमपि न वर्तते अत्र किं वर्तते अत्र भास् इत्यस्य पदसंज्ञा भवति केन सूत्रेण? स्वादिष्व सर्वनाम स्थाने सूत्रेण पदसंज्ञा वर्तते। पदान्त अयं सकारः पदान्त सकारस्य स्थाने किं भवति? रुत्वं भवत्येव। रुत्वस्य रेफः अवशिष्यते। पश्यतु इदानीं यः रेफः वर्तते स रु इत्यस्य रेफः अस्ति न वा? सुपरे सति। अतः अस्य स्थाने तु विसर्गः भवत्येव। अत्र तु विसर्गः भवति। विसर्गे सति एतादृशी स्थितिः। भाहासु अत्र एकस्मिन् पक्षे विसर्गस्य स्थाने विसर्गः अपरस्मिन् पक्षे विसर्जनीयस्य सः सूत्रेण सकारः भवति। भासु भासु इति रूपद्वयम्। अत्र विवादः नास्ति। विवादः अस्माकं कुत्र प्रचलन् अस्ति? प्रातिपदिकं वर्तते धूर् अग्रे अस्ति सुप्। अत्र अयं यः रेफः वर्तते स किं ससजुषो रुः इति सूत्रेण विहितः रेफः अस्ति वा? नास्ति। इत्युक्ते अयं रेफः रोः रेफः न वर्तते। रु इत्यस्य सम्बन्धिनः अयं रेफः नास्ति। सम्बन्धी अयं रेफः न वर्तते। तेन अत्र अस्य रेफस्य स्थाने विसर्गः न भवति। यद्यपि अयं पदान्ते वर्तते ततोपि अत्र विसर्गः न भवति। अपि तु केवलं रो रूपधाया दीर्घैकः सूत्रेण दीर्घः भवति। तथा च आदेशप्रत्यययोः इति सूत्रेण अत्र षत्वं भविष्यति। इणकुभ्याम् इण् प्रत्याहारे तु रेफः आगच्छति एव। तेन अत्र रूपं धूर्षु इति भवेत्। पूर्वत्र अत्रापि अस्माभिः दोषः कृतः तस्यापि मार्जनं जातम्। इदानीं श्रवणे ईषत् कटुता प्रतिभाति स्म ततोपि अहम् अनवधानं कृत्वा अग्रे गतवान् धूर्षु इत्यत्र। तथैव पुर् इत्यस्य प्रातिपदिकस्य सप्तमी वक्तौ बहुवचने किं रूपं भवेत्? पूर्षु इति रूपं। धूर्षु पूर्षु अत्र विसर्गः न भवति। केन कारणेन? रोः सुपि इति सूत्रेण नियमः कृतः। यदि रेफस्य विसर्गः कर्तव्यः चेत् रोः इत्यस्य रेफस्य विसर्गः भवति। नान्यस्य रेफस्य विसर्गः तेन अत्र विसर्गः न भवति। ज्ञातम् एतत्? धूर्षु पूर्षु हे पुः हे पुरौ हे पुरः। अग्रे धातुर्वर्तते जु। जु वेगितायां गतौ धातुर्वर्तते। जु धातोः क्विप् प्रत्यये कृते सति अत्र उच्यते एतद् यत् सूत्रं वर्तते भ्राज भास धुर्विद्युतोर्जि प्रीजुग्रावस्तुवः क्विप् इत्यस्मात् सूत्रात् अनन्तरं सूत्रं वर्तते अन्येभ्योऽपि दृश्यते। किं सूत्रमस्ति? अन्येभ्योऽपि दृश्यते। तस्मात् सूत्रात् दृश्यते इति अत्र पदम् आकृष्यते। एकस्य पदस्य उपरि आकर्षणं क्रियते भवति न वा? किञ्चित् पदं किं भवति? उपरिष्ठात् अधः आगच्छति। अनुवृत्तिः वर्तते। अनुवृत्तिः त्रिधा वर्तते। एका वर्तते गङ्गाश्रोतन्यायेन क्रमेण पदं सर्वैः सूत्रैः सह सम्बध्य अग्रे अग्रे गच्छति आगच्छति इति। एषा या अनुवृत्तिः वर्तते सा गङ्गाश्रोतन्यायेन अनुवृत्तिर्भवति। गङ्गा यदा प्रवहति तदा मध्ये मध्ये किं स्थानं त्यक्त्वा अग्रे अग्रे गच्छति वा? न क्रमेण तत्र अग्रे गच्छति। तथा च अपरः अनुवृत्तिः वर्तते मण्डुकप्लुतिन्यायः। इत्युक्ते तानि पदानि सर्वैः सूत्रैः सम्बध्य न अग्रे गच्छन्ति अपि तु मध्ये मध्ये आगच्छन्ति। मध्ये मध्ये तत्र केनचित् सूत्रेण सह सम्बध्य तदनन्तरं द्वित्रिसूत्रानन्तरं पुनः अन्यस्मिन् सूत्रे सम्बद्धानि भवन्ति। सा या अनुवृत्तिः वर्तते सा मण्डुकप्लुतिन्यायेन अनुवृत्तिः भवति। रेलयानेन वयं यात्रां कुर्मः। यात्रासमये किं भवति?
रेलयानं प्रतिस्थानके तिष्ठति वा? न, तत्र 200 किलोमीटर अनन्तरं वा 100 किलोमीटर अनन्तरं यत् बृहत् स्थानकं वर्तते तस्मिन् स्थाने तिष्ठति। हरिद्वारात् निर्गच्छति, कदाचन भवति चेत् रुड्की इत्यत्र तिष्ठति, तदनन्तरं सहारनपुर, तदनन्तरं मुजफ्फरनगर इति विशिष्टेषु स्थानेषु एव स्थानकेषु एव रेलयानं तिष्ठति, न तु सर्वेषु स्थानकेषु। तथैव किञ्चित् पदं मध्ये मध्ये उत्प्लुत्य आगच्छति, कूर्दनं कृत्वा कृत्वा आगच्छति, सा या अनुवृत्तिः सा भवति मण्डूकप्लुति अनुवृत्तिः। मण्डूकप्लुति, प्लुति इत्युक्ते भवति तस्य किं वर्तते, उड्डानं, उड्डयनम्, उड्डानं तु हिन्दीशब्दः स्यात्, उड्डयनं, कूर्दनं, मण्डूकः यथा कूर्दनं कुर्वन्ति, मण्डूकं जानासि? हाँ, तृतीया अनुवृत्तिर्वर्तते गंगाश्रोत, सिंहावलोकन। सिंहः यथा अग्रे गत्वा अपि कदाचन पृष्ठे कश्चन वर्तते चेत् पृष्ठे अपि शिरः तथैव किं वर्तते भ्रामयित्वा पश्यति पृष्ठे कः वर्तते इति। तथैव किञ्चित् पदम् अग्रिमे सूत्रे वर्तते, किन्तु पूर्वसूत्रे यदि तस्य अन्वयः क्रियते तदा तस्य नाम वर्तते आकर्षणं। किं भवति तत्र? आकर्षणं। सिंहावलोकेन अग्रिमस्य पदस्य आकर्षणं क्रियते। अस्मिन् सूत्रे अपि दृश्यते इति पदस्य अपकर्षणात्, अपकर्षणम् आकर्षणं दृशिग्रहणस्य अपकर्षात् उभौ क्रियावाची शब्दः। किम्? अपकर्षणम् आकर्षणं किन्तु तत्र केवलं विसर्गयोरेव भेदः वर्तते, धातुस्तु सह एव अस्ति। आकर्षणम् इत्यत्र आङ् उपसर्गः, अपकर्षणम् इत्यत्र अप उपसर्गः, अर्थभेदः नास्ति। अपकर्षणम् आकर्षणं दृशिग्रहणस्य अपकर्षात्। अस्मिन् सूत्रे दृशि इति पदस्य अपकर्षणं क्रियते, तस्मात् किं भवति अत्र जवतेः दीर्घः भवति, जु धातुः दीर्घः भवति। किं तस्य प्रयोजनं दृश्यते इति अपकर्षणेन अत्र किं सूच्यते? दृश्यते इति कथनेन अत्र का विशेषता आगच्छति इति जिज्ञासायाम् अत्र दृश्यते इति ग्रहणेन दीर्घोऽपि भवति। अन्यस्य विधेय संग्रहार्थं दृश्यते इति पदम् अत्र योज्यते। दृश्यते इति पदस्य सम्बन्धः कस्य कृते क्रियते? अन्यस्य कार्यस्यापि विधानाय। केवलं क्विप् प्रत्ययः एव भवति इति न, अपि तु अन्यत् कार्यमपि अत्र भवति। तत् कार्यं सर्वत्र न, केवलं जु धातुः एव दीर्घोऽपि भवति। जु वेगितायां गतौ इत्यस्मात् धातोः क्विप् प्रत्ययः स्यात्, तथा च धातोः ऊकारस्य दीर्घः स्यात् इति सूत्रेण एव एतत् कार्यद्वयं जु धातोः कृते विधीयते, न तु अन्यस्य धातोः कृते। सूत्रेषु 8 धातवः सन्ति, ततोपि दीर्घत्वस्य विधानं केवलं जु इत्यत्रैव क्रियते। तदेव अत्र लिखितं दृशिग्रहणस्य अपकर्षात्। दृशिग्रहणस्य अत्र सूत्रे अपकर्षणं कृतमस्ति, तस्मात् जवतेः दीर्घः, जवतेः, जवतेर्दीर्घः लिखितमस्ति न वा? जवते दीर्घः लिखितं, जवते दीर्घः, जवतेर्दीर्घः, जवतेः जु धातुः ष्टिप् निर्देशः वर्तते। जवतेर् दीर्घः लिखा है, जवते केवलं न, जवतेर्दीर्घः। किसमें प्रकार चढ़ा दे? दी, दीर्, जवतेर् दीर्, दी तस्य उपरि अपि रेफः भवेत्। एकः तु घकारस्य उपरि अस्ति एव, तस्मात् पूर्वमपि एकः रेफः अपेक्षते। जवतेर् दीर्घः। ज्ञायते वा अहं किं वदन् अस्मि? जवतेर्, जवतेर् दी इत्यस्य उपरि अपि रेफः अपेक्षते, तथा घकारस्य उपरि वर्तते। जु वेगितायां गतौ इत्यस्य धातोः दीर्घः भवति। दीर्घे सति किं भवति? जू। विप्रत्ययस्य तु लोपः, सुप्रत्यय कृते सति जूः। इदानीं प्रातिपदिकं दीर्घः वर्तते, दीर्घं दीर्घान्तं वर्तते, तेन जूः एकवचने जूः, द्विवचने जुवौ। किं सूत्रं प्रवर्तते अत्र? जुवौ कथं?
अचिष्णुधातुर्भ्युवङ्गौ इति अनेन सूत्रेण उवङ्गादेशः भवति। उवङ्गादेशे सति जु अग्रे औ जुवौ जुवः जुवः जूः इत्युक्ते यः वेगेन गच्छति सः स तु जूः वर्तते। विमानयानं जूः वर्तते। जू वेगेन गच्छति। जूः जुवौ जुवः जुवं जुवौ जुवः जुवा जूभ्यां जूभिः जुवे जूभ्यां जूभ्यः जुवः जूभ्यां जूभ्यः जुवः जुवोः जुवां जुवी जुवोः जूषु हे जूः हे जुवौ हे जुवः। अन्तिमः धातुर्वर्तते ग्रावन् उपपदपूर्वकः ष्टुय् स्तुतौ धातुर्वर्तते। ग्रावन् ग्रावन् इति पाषाणवाचकः वर्तते। पाषाणखण्डस्य वाचकः ग्रावन् शब्दः, किन्तु सः पाषाणखण्डः विशिष्टः पाषाणखण्डः। सोमयागे सोमलता वर्तते, तस्याः किं वर्तते रसस्य निष्पीडनं कर्तव्यमस्ति। लतायाः यानि पत्राणि तेभ्यः पत्रेभ्यः रसस्य निष्कासनं कर्तव्यं। तदर्थम् एकः पाषाणखण्डः वर्तते। तस्मिन् पाषाणखण्डे तस्य सङ्घटनं कृत्वा रसः निष्कास्यते, निष्पीडनं तथैव तादृशः वर्तते सः। सः यः पाषाणखण्डः तस्य नाम वर्तते ग्रावा। ग्रावन् प्रातिपदिकस्य प्रथमा विभक्ते एकवचने भवति ग्रावा। ग्रावाणं स्तौति। यः ऋत्विक् वर्तते कश्चन, तत्र यः भवति पूजकः अर्चकः, चत्वारः ऋत्विजः वर्तन्ते। तत्र भिन्नस्य भिन्नस्य वेदस्य भिन्नः भिन्नः ऋत्विक् भवति। तत्र ग्रावाणं स्तौति। कश्चन ऋत्विक् किं करोति? ग्रावाणं स्तौति। यदा भवन्तः अपि कदाचित् कस्मिंश्चित् स्थले अनुष्ठानार्थं गच्छन्ति, तत्र चत्वारः पञ्च वा जनाः वर्तन्ते, तदा तेषां सर्वेषां भिन्नानि भिन्नानि कार्याणि भवन्ति। कः किं कार्यं कुर्यात्, कः किं कार्यं कुर्यात् इति तत्र विभाजनं वर्तते। तथैव कस्यचित् ऋत्विजः कार्यं वर्तते ग्रावणः स्तुतिकरणं। ग्रावाणं स्तौति। अत्र ग्रावन् उपपदपूर्वकात् ष्टुय् स्तुतौ धातोः प्रकृतेन सूत्रेण पिप् प्रत्ययः विधीयते। पिप् प्रत्यये सति किं भवति? अलौकिक विग्रहः वर्तते ग्रावन् गस् ष्टुय् पिप्। ष्टुय् धातोः पिप् प्रत्ययः। तदनन्तरं सर्वस्य प्रातिपदिक संज्ञा भवति पिप् प्रत्ययस्य लोपः। प्रातिपदिक संज्ञानन्तरं भविष्यति। यद्यपि कृदन्तम् इदानीं जातम्, इदानीमपि प्रातिपदिक संज्ञा अस्ति एव। कस्य? ग्रावन् गस् स्तु ष्टुय् वा ष्टुय् इत्यस्य स्तु भवति धात्वादेः शः सः इत्यनेन सूत्रेण। ग्रावन् गस् स्तु अग्रे कः प्रत्ययः? क्विप् प्रत्ययः। तत्र क्विप् प्रत्ययस्य तु सर्वापहारी लोपः भवति, किन्तु तस्मिन् प्रत्यये परे सति स्तु अस्य धातोः उकारस्य तुकागमः भवति। ह्रस्वस्य पितिकृति तुक् इति सूत्रेण तुकागमे सति स्तुत् कृदन्तः शब्दः वर्तते। स्तुत् पृष्ठे वर्तते ग्रावन् गस् स्तुत्। इदानीं किं भवति? ग्रावन् इत्यस्य उपपदस्य स्तुत् इति कृदन्तेन सह समासः भवति। समासे सति प्रातिपदिकभूतस्य अवयवः, प्रातिपदिकस्य अवयवभूतस्य सुपप्रत्ययस्य लुक् भवति। लुकि सति का स्थितिः? ग्रावन् स्तुत्। ग्रावन् स्तुत्। तदनन्तरं ग्रावन् शब्दस्य यः नकारः वर्तते तस्य न लोपः प्रातिपदिकान्तस्य सूत्रेण लोपः भवति। ग्रावस्तुत् प्रातिपदिकं किं वर्तते? ग्रावस्तुत् इति प्रातिपदिकं। प्रथमा विभक्तेः एकवचने सुप्रत्ययः तस्य हलिङ्ग्याभ्यो दीर्घात् सूतिस्य पृक्तं सूत्रेण लोपे सति रूपं भवति ग्रावस्तुत्। ग्रावस्तुत् वावसाने सूत्रेण
एक ग्रावाणं स्तौति, यः पाषाणखण्डस्य स्तुतिं करोति, प्रशंसां करोति, सः ऋत्विक् वर्तते। ग्रावस्तुत्, तस्य पाषाणखण्डस्य यः प्रशंसनं करोति सः ऋत्विक् विशेष वर्तते। ग्रावस्तुत्, ग्रावस्तुतौ, ग्रावस्तुतः, ग्रावस्तुतं, ग्रावस्तुतौ, ग्रावस्तुतः, ग्रावस्तुता, ग्रावस्तुद्भ्यां, ग्रावस्तुद्भिः, ग्रावस्तुते, ग्रावस्तुद्भ्यां, ग्रावस्तुद्भ्यः, ग्रावस्तुतः, ग्रावस्तुद्भ्यां, ग्रावस्तुद्भ्यः, ग्रावस्तुतः, ग्रावस्तुतोः, ग्रावस्तुतां, ग्रावस्तुति, ग्रावस्तुतोः, ग्रावस्तुतु, ग्रावत्स्तुत्सु, स्तुत्सु, हे ग्रावत, ग्रावस्तुत, हे ग्रावस्तुतौ, हे ग्रावस्तुतः। समाप्तः। अयं योगवा इदं सूत्रं समाप्तम्। अग्रे निदान एकं वार्तिकं वर्तते। अनेन वार्तिकेन अपि पिप् प्रत्ययः विधीयते। विशिष्टेभ्यः धातुभ्यः केभ्यश्चित् धातुभ्यः अनेन वार्तिकेन अपि पिप् प्रत्ययः विधीयते। अन्यस्यापि कार्यस्य विधानं क्रियते। वार्तिकं पठन्तु। पिप् वचि प्रच्छायतस्तुकट ऋजुश्रीणां दीर्घो सम्प्रसारणञ्च। पिप् वचि प्रच्छायतस्तुकट ऋजुश्रीणां ऋजुश्रीणां दीर्घो सम्प्रसारणञ्च। पिप् प्रथमा विभक्ते एकवचनं वर्तते। पिप् वचि प्रच्छायतस्तुकट ऋजुश्रीणां षष्ठी विभक्तेः बहुवचनं। दीर्घ इति प्रथमा विभक्ते एकवचनम्। असम्प्रसारणं प्रथमा विभक्तेः एकवचनं च अस्ति अव्ययम्। एतेभ्यः धातुभ्यः क्विप् प्रत्ययः स्यात् तथा च येषां धातूनां दीर्घः कार्यत्रयम् अनेन क्रियते सूत्रेण वार्तिकेन। एकं तु क्विप् प्रत्ययः विधीयते, द्वितीयं धातुः दीर्घः विधीयते, तृतीयं कार्यम् असम्प्रसारणं, सम्प्रसारणस्य अभावः अपि अत्र सूत्रेण विधीयते। यत्र सम्प्रसारणं प्राप्तं तस्य निषेधः अपि वार्तिकेन क्रियते। केषां धातूनां सम्बन्धि इदं सूत्रं वर्तते। वचि प्रथमः धातुर्वर्तते वच धातुः, वच परिभाषणे धातुः। वा ब्रू धातोः यः वच आदेशः भवति तं विषयीकरोति वचि इति पदं। वच धातुः। द्वितीय धातुः वर्तते प्रच्छि। प्रच्छि इत्युक्ते प्रच्छगिप्सायां धातुः। तृतीय धातुर्वर्तते आयतस्तु। आयत उपपदपूर्वकः स्तु धातुः। यथा पूर्वं ग्रावस्तुत् आसीत्, ग्राव उपपदपूर्वकः स्तु धातुः, तथैव अत्र किं वर्तते वार्तिके। आयतपूर्वकः स्तु धातुः, कटपूर्वकः प्रू धातुः, पृङ्गतौ धातुः। कति धातवः अभवन्? कथं भवन्तः किं जनपद अधिकारिणः परीक्षायाम् उत्तीर्णाः भविष्यन्ति भवन्तः? 4 धातु। कलेक्टर् परीक्षायां 4 धातु। चत्वारः। तदनन्तरं पञ्चमः धातुर्वर्तते जु, वेगितायां गतौ। अन्तिमः धातुर्वर्तते श्री, सेवायाम्। एतेषां धातूनां दीर्घः स्यात्, पिप् प्रत्ययश्च स्यात्, तथा च असम्प्रसारणं, सम्प्रसारणं न स्यात् इति कार्यत्रयं वार्तिकेन उच्यते। प्रथमः धातुः कः वर्तते? वच धातुर्वर्तते। अस्मात् पिप् प्रत्यये कृते सति वच पिप् प्रत्ययस्य तु सर्वपारि लोपः। अनेनैव वार्तिकेन अत्र दीर्घोऽपि विधीयते। वच धातोः अकारस्य दीर्घः भवति वाच्। प्रातिपदिकं किं भवति? वाच्। वाच् प्रातिपदिकस्य प्रथमा विभक्ते एकवचने किं रूपं? वाचः। नहीं, वाच। लम्बकरणाः भवन्तः।
चोः कुः इत्यत्र सूत्रेण किं भवति? कृत्वा हा? उत्तम भवति। वाक् वाक् वक्ति इति वाक्। वाक्। यह वदति स भवति वाक्, वाक् बोलने वाला। वाक् वक्ता वाक्। वाक् वाग्। वाचो वाचा। वाचः। वाचं वाचो वाचः। वाचः। वाचा वाग्भ्यां वाग्भ्यां वाग्भिः। वाचे वाग्भ्यां वाग्भ्यः। वाचः वाग्भ्यां वाग्भ्यः। वाचः वाचोः वाचां। वाची वाचोः वाक्षु। वाक्षु। हे वाक् हे वाग् हे वाचो हे वाचा। वच धातुर्वर्तते। द्वितीयः धातुः कः अस्ति? प्रच् प्रच्छी धातुर्वर्तते। प्रच्छी प्रच्छ एक निर्देशः वर्तते। प्रच्छ धातुः। प्रच्छ धातुः क्विप् प्रत्यये कृते सति किं भवति? अत्र क्विप् प्रत्यये परे सति प्रच्छ धातोः यः छकारः वर्तते न प्रच्छ, तत्र तस्मात् पूर्वं तुक् आगमः जातः अस्ति। छे च इति सूत्रेण तुक् आगमः, तथा च तस्य स्थाने पुनः स्तोष्टुनाष्टुः इति सूत्रेण चकारादेशेन प्रच्छ इति तथा गच्छ आदेशः कः वर्तते? गच्छ। इषु गमियमां छः मकारस्य स्थाने केवलं छकारादेशः गच्छ गच्छति इति रूपं भवेत् गच्छति। किन्तु तत्र छकारे परे सति किं भवति? ह्रस्वस्य तुक् आगमः भवति। तुक् आगमे सति गच्छति पृच्छति इति रूपाणि भवन्ति। तुका सह यः छकारः वर्तते, तुक् आगमेन सह यः छकारः वर्तते, तस्य स्थाने षकार आदेश विधानाय सूत्रमग्रिमं प्रवर्तते। तस्य स्थाने कः आदेशः भवति? षकारः भवति। यथा किं वर्तते? अस्माकं धातुर्वर्तते प्रच्छ। अस्तु, तस्य नास्ति आवश्यकता, भवन्तः जानन्तु। प्रच्छ धातुः। प्रच्छ धातुः अस्मात् धातोः पिप् प्रत्यये कृते सति पिप् यदा परे वर्तते तदा किं भवति? तुका सह यः छकारः वर्तते, तुक् के सहित जो अयं किम् अस्ति? चकार यः श्रूयते स वर्तते तुक्। तुक् आगम स तुक् वर्तते। तेन सहितः यः छकारः, तयोः उभयोः स्थाने कः आदेशः भवति? सकार षकार आदेशः भवति। कदा भवति? पिप् परे पिप् प्रत्ययः परे वर्तते, अनुनासिकः परे वर्तते, अथवा झलादि कितिङ्गिति प्रत्यये परे सति। तुका सह यः छकारः वर्तते तस्य स्थाने षकारः भवति इति षकारविधानाय सूत्रम् अग्रिमं प्रवर्तते। छ्वोः षूडनुनासिके च। छो सूड अनुनासिके च। छ्वोः षष्ठी भक्ते द्विवचनं। शूट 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 करना इति न, शूट प्रथमा विभक्तेः एकवचनम्। अनुनासिके सप्तमी विभक्ते एकवचनं। च इत्याभ्ययम्। छ्वोः इत्युक्ते तुका सह यः छकारः वर्तते, सत्तुक्कस्य सतुक्कस्य तुका सह वर्तते इति सतुकः सतुक्कः। सतुकः शेषाद् विभाषा सूत्रेण कप् प्रत्ययः अन्तिमे। बहुव्रीहि समासः। हाँ, बहुव्रीहि समासः वर्तते। धर्मक्षेत्र नहीं हो ना? महायशस्कः यशस्कः, महत् यशः यस्य सः महायशः। महायशस्कः। तथैव अत्र तुका सह वर्तते इति सतुक्कः। तुका सह वर्तते इति सतुक्कः। तस्य तस्य कस्य? छस्य। तुका सह कः वर्तते? छस्य छकारः। तुका सह कः अस्ति? छकारः। तुक् इति आगमेन सहितः यः छकारः, तस्य छकारस्य स्थाने सका कः आदेशः? सुट् ष आदेशः। तथा च वस्य च वकारस्य स्थाने उठ् उठ् इति आदेशः। वकारस्य स्थाने उठ्। अत्र वकारस्य नास्ति उदाहरणं, वकारस्य उदाहरणं भिन्नं वर्तते। वकारस्य स्थाने यत्र ऊठ् भवति, यदा दीव् धातुर्वर्तते, दीव् धातोः यदा किं भवति? प्रत्यय भवतु क्विप् प्रत्यये भवतु, तत्र ऊठ् इति भवति। दीव् धातुः अपि किं भवति? उठ्। ऊठ्
तदा अस्य वकारस्य स्थाने ऊठ इति सम्पद्यते। जी वकारस्य स्थाने किं भवति? ऊठ ऊठ। वकारस्य स्थाने ऊठ भवति। तुकासः छकारस्य स्थाने श भवति, शकारादेशः भवति। अनेन सूत्रेण जी परनिमित्तं किम् अस्ति? क्विप् अनुनासिक परे सति सति अनुनासिकः कश्चन वर्णः परे वर्तते, पिप् परे वर्तते, जी अथवा झलादौ किति गिति प्रत्यये परे परे सति। वृत्तिम् एकवारं पुनः पश्यन्तु। सतुक्कस्य छस्य वस्य च क्रमात् तुकासहितः यः छकारः तस्य स्थाने वकारस्य च स्थाने क्रमेण षकार ऊठ इति आदेशौ स्याताम् इति आदेशौ स्याताम् स्याताम्। तदा अनुनासिके अनुनासिक वर्णे परे सति जी पिप् प्रत्यये परे सति झलादौ किति गिति च प्रत्यये परे परे सति सति। प्रकृतस्थले पिप् प्रत्यये परे वर्तते, जी तस्मिन् परे सति किं भवति? तुकासः छकारस्य स्थाने श षकारादेशः भवति। जी तथा च केन सूत्रेण अयं क्विप् विहितः? क्विप् वचि प्रच्छायतस्तुकटपृजुश्रीणां दीर्घो सम्प्रसारणञ्च इति वार्तिकेन क्विप् प्रत्ययः विहितः। येन क्विप् प्रत्ययः विहितः तेनैव वार्तिकेन किं विहितं? दीर्घस्यापि विधानं कृतं। जी दीर्घः अत्र दीर्घोऽपि भवति। जी तथा च क्विप् प्रत्ययस्य लोपः तु भवत्येव। जी स तु न अनेन वार्तिकेन न क्रियते लोपः। वार्तिकस्य क्विप् प्रत्ययस्य लोपः भिन्नेन भिन्नेन सूत्रेण भवति। ककारस्य इत्संज्ञा दशकोत्तद्धिते सूत्रेण, पकारस्य हलन्त्यं सूत्रेण इत्संज्ञा, तयोरुभयोर्लोपः। तदनन्तरम् ईकार उच्चारणार्थः, वकारस्य वेरपृक्तस्य लोपः भवति। प्राश् इति जातं। प्रातिपदिकं किम् अभवत्? प्राश् इति प्रातिपदिकस्य प्रथमाविभक्ते एकवचने सुप्रत्यये जाते सति सुप्रत्ययस्य तु हलिग्याभ्युदीर्घा सुतिस्य पृक्तं हल् सूत्रेण लोपः भवति। षकारस्य स्थाने मूर्धन्य षकारः भवति। केन सूत्रेण भवति? केन सूत्रेण भवति? भ्रष्ट भ्रष्ट सृज मृज यज राज भ्राज छशाम् षकारान्तस्य अपि स्थाने षत्वं भवति। तत्र छशाम् षकारान्तं षकारान्तं तस्य स्थाने ष भवति। तेन सूत्रेण षत्वे सति भवति प्राश्। प्राश् इति वर्तते। प्रत्ययस्य तु लोपः अभवत्, प्राश्। तदनन्तरं झलां जषन्ते सूत्रेण डकारः भवति। वावसाने सूत्रेण वैकल्पिके चर्त्वे कृते सति प्राट् प्राड्। पृच्छति इति प्राट्। यः प्रश्नकर्ता वर्तते, यः प्रश्नं पृच्छति सः भवति प्राट्। प्राट् प्राड्। प्राशौ प्राशः, प्राशं प्राशौ प्राशः, प्राशा प्राड्भ्यां प्राड्भिः, प्राशे प्राड्भ्यां प्राड्भ्यः, प्राशः प्राड्भ्यां प्राड्भ्यः, प्राशा प्राशो प्राशां, प्राशी प्राशोः प्राट्सु। अत्रापि एकः विचारः कर्तव्यः। यद्यपि अयं नास्ति विचारस्य विषये सम्प्रति, भवतां चिन्तनस्य विषयः, किन्तु भवन्तः चिन्तनमेव न कुर्वन्ति। केवलं पुस्तकं गृहीत्वा अत्र आगच्छन्ति। लिखितवन्तः तद्रूपं जग्मी बस्। अस्मिन् विषये गमधातोः क्वसु प्रत्यये कृते सति केवलं दण्डं स्वीकृत्य कृतकार्याः भवन्तः अभवन्। प्राड् अग्रे सुप्रत्यये वर्तते। अत्र किं भवति? डः सि धुट् इति सूत्रेण धुडागमः भवति। खरिच सूत्रेण चर्त्वं भवति। उभयत्र चर्त्वं भवति। प्राट्सु प्राट्सु इति रूपं जानासि? ज्ञातवान्? कथं न तर्हि तच्च चिन्तनं कृत्वा आगच्छतु अत्र अग्रे श्वः। कथं प्राट्सु इति रूपं जातं? प्राक्षु न प्राक्षु न। ककार कुतः आगच्छति? प्राट्सु प्राट्सु विकल्पेन भवति धुडागमः। यस्मिन् पक्षे धुडागमः न भवति तस्मिन् पक्षे प्राट्सु। धुडागम पक्षे प्राट्सु। धुडागम तत्र भवति डहस्य धुट् इति सूत्रेण। तस्य विचारं चिन्तनं कुर्वन्तु। अग्रे पृष्ठे चिन्तनं कर्तव्यं भवति। केवलं सूत्राणां कण्ठस्थीकरणमेव चिन्तनं वा?
अर्धहोरामध्ये सूत्राणि कण्ठस्थीकृत्य पुनः चिन्तनम् अस्माकम् अभवत्। वयं तु कृतकार्यः। दीनमध्ये केवलम् अर्धहोरापर्यन्तं चिन्तनम् इति एव वर्तते वा? चिन्तनम् इत्युक्ते कण्ठस्थीकरणं तावत् पर्याप्तं नास्ति। तत्र मध्ये मध्ये कानि कानि सूत्राणि आगच्छन्ति तेषां सर्वेषां लेखनं कुर्वन्तु सम्यक् प्रकारेण। कृदन्तप्रकरणं बहु महत्त्वपूर्णम्। अस्तु, तत्र जातं पृच्छति इति प्राट्। जी। अग्रे एकः धातुर्वर्तते वार्तिके, आयतपूर्वकः स्तु धातुः। धातु वर्तते। आयतं स्तौति, स्तौति। आयतङ्गस् स्तु धातोः क्विप् प्रत्ययः। क्विप् प्रत्ययस्य सर्वपरि लोपः। लोपः। पुनः स्तुत् इति किं तत्र अभवत्? स्तुत्। एकनिमेषः, तत्र कथं ह्रस्वस्य पिति कृति तुक् इति सूत्रेण तुक् न कृतः, ज्ञातवान् इदानीम्। आयतपूर्वकः स्तु धातुर्वर्तते। जी। अलौकिक विग्रह कः अस्ति? आयत गस् स्तु। स्तु धातुः क्विप् प्रत्ययः। क्विप् प्रत्ययस्य तु लोपः भवति।